सभी भाई बहनों को जय श्री राम। दोस्तों, आज के वीडियो में हम बात करने वाले हैं कि अगर किसी तांत्रिक द्वारा आपको कुछ खिला पिला दिया गया है, किसी भगत द्वारा कुछ खिला पिला दिया गया है और शरीर में प्रेत बाधा स्थापित कर दी गई है, तंत्र बाधा स्थापित कर दी गई है, जिसके कारण आपको तरह तरह की समस्याएं रहती हैं, तो उसके समाधान के लिए आज के वीडियो में मंत्र के माध्यम से आपको मैं इलाज बताने वाला हूं और किस किस प्रकार की समस्याएं रहती हैं वो आपको बता देता हूं। महिलाएं जो होती हैं, माता बहनें जो होती हैं, उनको पीरियड से संबंधित, मासिक धर्म से संबंधित समस्याएं रहनी शुरू हो जाती हैं। जैसे कि कितना भी इलाज कराएं, वाइट डिस्चार्ज की समस्या नहीं समाप्त होती। पेट दर्द उनको बना रहता है, नाभि से नीचे के हिस्से में उनको दर्द बना ही रहता है और पीरियड्स में उनको महीने में 2 से 3 बार 4 बार आ जाते हैं या 3-3 4-4 महीने तक पीरियड्स नहीं होते। इस प्रकार की समस्याएं उन्हें होती रहती है। गायनेकोलॉजिस्ट के पास वो जाते रहते हैं और उसके बावजूद उनकी समस्या का समाधान नहीं हो पाता। डायग्नोस ही नहीं होती प्रॉब्लम, डायग्नोस होती है तो दवाइयाँ काम नहीं करती या कुछ गलत डायग्नोस होता है। और बाकी जो घर के सदस्य होते हैं उनको क्या परेशानी होती है, उनको अपच की समस्या बनी रहती है, इंडाइजेशन की समस्या बनी रहती है, उल्टी आती रहती है और पेट में एक हिस्से में कहीं ना कहीं दर्द उन्हें बना ही रहता है और कोई दवाई काम नहीं करती। और शरीर के किसी भी हिस्से में जब दिक्कत होती है, जैसे छाती में दिक्कत हुई तो वो, जैसे बच्चों को हुई तो निमोनिया हो जाता है, बड़ों को हुआ तो वो ट्यूबरक्लोसिस बन जाती है, अस्थमा बन जाता है, COPD बन जाता है, मतलब एक बड़ी समस्या उनको बन जाती है। हार्ट में हुई तो किसी प्रकार का कोई हार्ट अटैक, बहुत ज़्यादा कोलेस्ट्रॉल बढ़ जाना, वो समस्या उनकी बढ़ती हुई चली जाती है जब तांत्रिक द्वारा कुछ खिलाया पिलाया गया होता है। शरीर का जो हिस्सा आपका पहले से कमज़ोर है उस पर बहुत ज़्यादा असर पड़ता है। तो इस प्रकार की समस्या जो मैंने आपको बताई, अगर आपको भी इस प्रकार की समस्याएं हैं तो आज के वीडियो में हनुमान जी का एक मैं मंत्र बोलकर दिखाऊंगा 108 बार और विधि बताऊंगा कि उस मंत्र का प्रयोग आपको किस प्रकार से करना है। उस मंत्र का आपको प्रयोग करना है और जो विधि बताऊं उस विधि के अनुसार आपको अपना उपचार करना है, निश्चित तौर पर आपको आराम मिलेगा। तो चलिए दोस्तों, अब मैं मंत्र को 108 बार आपको बोलकर दिखाता हूँ। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय। वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मरकटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय परविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। ओम हरि मर्कटाय महाबालाय वीर वीराय पर्यंत्र भय परतंत्र भय प्रविद्य छेद्य छेद्य। अब मैं आपको विधि बता रहा हूँ, विधि का प्रयोग कैसे करना है। आपको लौंग, इलायची और किशमिश ले लेनी है एक बर्तन में। 10-10 या 20-20 ग्राम ले लेना। आप ज़्यादा ले सकते हैं, 50-50 ग्राम, 100-100 ग्राम, 250-250 ग्राम, जितने आपके घर पर परिवार के सदस्य हैं उस प्रकार से आप इन्हें ले सकते हैं। हनुमान जी के सामने या हनुमान जी के नाम से आपको 2 अगरबत्ती जलानी है या धूपबत्ती जलानी है और हनुमान जी से आपकी जो समस्या है उसके समाधान के लिए आपको प्रार्थना करनी है। चाहे आपको उल्टी आती है, आपके पेट में दर्द रहता है, जो भी आपको समस्या रहती है आपको प्रार्थना करनी है, उनसे प्रार्थना करनी है। इस मंत्र के माध्यम से जो लौंग, इलायची और किशमिश है इसको अभिमंत्रित कर दीजिए। जितना ज़्यादा अभिमंत्रित होगा उतना ज़्यादा अच्छा रहेगा। डेली आपको ये प्रयोग करना है, प्रत्येक दिन ये प्रयोग करना है। लगातार 3 महीने तक आपको ये प्रयोग करना है। 21 दिन के अंदर आप पाएंगे कि आपकी समस्या जो पहले बनी हुई थी, जो पेट में दर्द था, माताओं और बहनों को जो समस्या चल रही थी, उस समस्या में आपको आराम आना शुरू हो जाएगा। प्रत्येक दिन सुबह शाम, जैसे 2 लौंग खा ली, शाम को 2 इलायची खा ली, या 1 लौंग और 1 किशमिश खा ली, या 1 इलायची और 1 किशमिश खा ली, इस प्रकार से आप इन चीज़ों का प्रयोग कर सकते हैं। ऐसे भाई बहन जिनको लौंग इलायची खाने में अच्छी नहीं लगती, वो पानी के साथ इसका प्रयोग कर सकते हैं, पानी के साथ इसका सेवन कर सकते हैं। लौंग खाकर पानी पी सकते हैं, उतना ही काम करेगी। पेट में चीज़ जानी ज़रूरी है ताकि जो भी चीज़ें स्थापित करी गई हैं भक्त द्वारा या तांत्रिक द्वारा, वो सब शरीर से बाहर निकल जाएं और पूर्ण रूप से आपका इलाज हो पाए। तो 3 महीने कम से कम ये प्रयोग करना है, ज़्यादा भी कर सकते हैं करना चाहें तो। और जो भाई बहन प्रयोग करेंगे वो मंत्र को ज़्यादा से ज़्यादा सुने, सुनने से आपको लाभ मिलेगा, आपकी समस्या समाप्त होगी। कोई आपका कमेंट है तो आप कमेंट के माध्यम से पूछ सकते हैं, कोई मन में आपके प्रश्न आता है तो आप पूछ सकते हैं। चलिए दोस्तों, आज के वीडियो में इतना ही। मिलेंगे इसी तरह की जानकारी के साथ अपने अगले वीडियो में। तब तक के लिए जय श्री राम।